शेवटचा मार्गशीर्ष गुरुवार व अमावस्या निमित्ताने अवश्य करा श्री महालक्ष्मीस्तोत्र अनाद्यानंतर जननी देणुर वंदे महालक्ष्मी परमेश्वरी नामजात्यादिपेण स्थितां त्वां परमेश्वरीं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं व्यक्ताव्यक्तस्वरूपेण कृत्स्नं व्याप्य व्यवस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं भक्तानन्दप्रदां पूर्णाम् पूर्णकामकरीं परां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं अन्तर्यात्म्यात्मना विश्वां नपुर्य हृदिसंस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं सर्पदैत्यविनाशार्थं लक्ष्मीरूपां व्यवस्थिताम् श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं भुक्तिं मुक्तिं च या संस्थितां करवीरके श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं सर्वाभयप्रदां देवीं सर्वसंशयनाशिनीं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरी